नमो नमः। केंद्रीय संस्कृत विश्वविद्यालयः तस्य एतत् अनौपचारिक संस्कृत शिक्षण केंद्र एतस्य संस्कृत भाषा प्रमाणपत्रीय पाठ्यक्रमवर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। गतदिवसे वयं वाक्यविस्तरः पुस्तकस्य दशमं पाठं पठितवन्तः। अद्य पर्यन्तं वयं वाक्यविस्तरस्य प्रथमपाठतः दशमपाठ पर्यन्तम् एकादश द्वादश त्रयोदश एकादशपाठतः त्रयोदशपाठपर्यन्तं पाठान् पठितवन्तः। अर्थात् प्रारम्भे प्रथमपाठतः त्रयोदशपाठपर्यन्तं वाक्यविस्तरः पुस्तकं पठितवन्तः। सम्यक् अस्ति? आचार्य। मध्ये सप्तम अष्टम नवम दशम पाठाः अवशिष्टाः आसन्। तान् अपि वयं पठितवन्तः। सप्तम अष्टम नवम दशम पाठाः अवशिष्टाः आसन्। सप्तमः पाठः अवशिष्टः अस्ति, आसीत्। अवशिष्टः आसीत्, बाकी था। अधुना अवशिष्टः नास्ति। अष्टमः पाठः अवशिष्टः आसीत्, अधुना अवशिष्टः नास्ति। अवशिष्टः अहं न जानामि। बाकी अवशिष्ट बाकी थे वो पाठ में। हाँ, समझा। धन्यवाद। आवाज दूर से आ रही है ऐसा लगता है। आवाज दूर से आ रही है। हेडफोन चेंज किया है मैंने, इसलिए पूछा था प्रारंभ में। आवाज सबको ऐसा हो रहा है, आवाज दूर से आ रही है। एकदम क्लियर नहीं नहीं आता। क्लियर नहीं आ रहा है। बाकी दूर से सबको आती लगती है। पड़ेगा। अच्छा प्लीज पार्टिसिपेंट्स अपना माइक। ठीक है, एक बार फिर से ट्राई करता हूँ। यदि नहीं आती तो इसको चेंज करता हूँ। हाँ, अधुना पश्यन्तु ध्वनिः सम्यक् अस्ति वा? थोड़ी कठिनाई है। अस्तु। अधुना ध्वनिः स्पष्टः अस्ति? स्पष्ट। अस्तु, बहु स्पष्टः, सम्यक् अस्ति। अन्ये सर्वे माइक म्यूट कुर्वन्तु कृपया। यदि आवश्यकं तर्हि चैट बॉक्स मध्ये सन्देशं लेखितुं शक्नुवन्ति। अस्तु, संजय महोदय कृपया नाम वदतु। मम नाम संजयः। सुन्दरं, बहु उत्तमम्। रक्षन्दा महोदय एकं वाक्यं वदतु। किमपि एकं वाक्यं। मम नाम रक्षन्दा। अहं कुड्चडे नगरे निवसामि। सुन्दरं, चित्रा महोदय एकं सुभाषितं वदतु। सुभाषितम्। आम्, एकं सुभाषितं पठतु। आं महोदय। अयं निजः परो वेत्ति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। सुन्दरं। डॉक्टर अम्बरीश महोदय कृपया परिचयं वदतु। मम नाम अम्बरीशः। अहं वैद्यः अस्मि।
सुन्दरं, बहु उत्तमम्। मिता महोदया, पुस्तकस्य नाम पठतु। एतत् मम पुस्तकम्। पुस्तकस्य नामस्य वाक्यव्यवहारः। पुस्तकस्य नाम वाक्यव्यवहारः, सुन्दरम्। नेहा महोदया, एकं वाक्यं लिखतु। लता महोदया, दूरवाणीं पश्यतु। मंजुला महोदया, पुस्तकं स्वीकरोतु। अहं पुस्तकं पश्यामि। अहं पुस्तकं पश्यामि। संजय महोदय, भवान् पुस्तकं पश्यतु। अहं पुस्तकम् उद्घाटयामि। कृतिका महोदया, भवती पुस्तकम् उद्घाटयतु। अहम् उद्घाटयामि, भवती उद्घाटयतु। अहं वाक्यं पठामि। अहं वाक्यं पठामि। मनीषा महोदया, भवती वाक्यं पठतु। अहं नाम लिखामि। पूजा महोदया, भवती नाम लिखतु। पूर्वा महोदया, कृपया उत्तिष्ठतु। कृपया उपविशतु। अहम् उपविशामि, भवती उपविशतु। अहम् उत्तिष्ठामि, भवान् उत्तिष्ठतु। अहम् उत्तिष्ठामि, सः उत्तिष्ठति, भवान् उत्तिष्ठतु। अहं लिखामि, सः लिखति, भवान् लिखतु। अहं पश्यामि, सः पश्यति, भवान् पश्यतु। अहं कानिचन वाक्यानि वदामि। वाक्यानि उक्तवान्। अर्थः स्पष्टः वा? अहं पठामि, भवान् पठति। पठनार्थं निर्देशः अस्ति, पठतु। लेखनार्थं निर्देशः अस्ति, कृपया लिखतु। अहं नाम वदामि। मम नाम राजेशः, कृपया नाम वदतु। अहं वदामि, सः वदति, भवती वदतु। समीचीनम्। एतानि आज्ञार्थकवाक्यानि सन्ति। सर्वेषां स्पष्टता अस्ति अथवा कुत्रचित् कस्यचित् कष्टम् अस्ति? स्पष्टता अस्ति। कष्टम् अस्ति। कष्टं नास्ति। समीचीनम्। स्पष्टम् अस्ति महोदय। कस्य स्पष्टं नास्ति? रक्षन्दा महोदय, कष्टं नास्ति अथवा स्पष्टं नास्ति? कष्टं नास्ति, कष्टं। कष्टं नास्ति, तर्हि सम्यक्। अहं पठामि, भवान् पठतु, भवती पठतु। अहं लिखामि, भवान् लिखतु, भवती लिखतु। अहं वदामि, भवान् वदतु, भवती वदतु। क्रियां कर्तुम् अहं निर्देशं करोमि, एतत् करोतु। अधुना अहं कानिचित् क्रियापदानि वदामि, भवन्तः अनुकरणं कुर्वन्तु। वदतु, वदन्तु, वदतु। वदतु वदतु पठतु, पठतु। पठतु
लिखतु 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 खादतु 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 पिबतु पिबतु पश्यतु पश्यतु ददातु ददातु स्वीकरोतु। स्वीकरोतु हाँ, प्रथमदिवसे मध्ये वयं पठितवन्तः पञ्चमः पाठः वाक्यव्यवहारपुस्तकस्य पञ्चमः। बालकः पठति, बालिका लिखति, छात्रः पुस्तकं स्वीकरोति, शिक्षकः पाठयति, पुत्रः खादति। अधुना अस्ति छात्रः अहं पठामि, छात्रः पठतु। अहं लिखामि, छात्रा लिखतु। अहं वदामि, बालकः वदतु। अहं पाठयामि, शिक्षकः पाठयतु। अहं क्रीडामि, बालकः क्रीडतु। भवान् क्रीडतु, भवती क्रीडतु। क्रीडतु, क्रीडति परिवर्तनं क्रीडतु। क्रीडति तथा क्रीडतु क्रियापदद्वयं, किन्तु भेदः अस्ति, अर्थस्य भेदः। अवगच्छन्ति भेदम्? वर्तमानकाल अज्ञात आज्ञाकारी आज्ञार्थे समीचीनम्। आज्ञार्थे अस्ति वदतु। वदति वर्तमानकाले, वदतु आज्ञार्थः। अस्तु, भवान् वदतु, भवान् वदति, भवान् वदतु। किञ्चित् अभ्यासं कुर्मः। अहं क्रियापदानि अत्र दर्शयामि, भवन्तः दृष्ट्वा वदन्तु। एकक्षणम्। क्रियापदफलकम् आगच्छति वा सम्मुखे? एकवारं पश्यन्तु। हाँ, एकक्षणम् एकक्षणम्। अस्ति अधुना? आम् आचार्य जी। समीचीनम्। अहं वर्तमानकालं वदामि, प्रथमपङ्क्तिं। भवन्तः तृतीयपङ्क्तिं वदन्तु। अहं गच्छति वदामि, भवन्तः किं वदन्ति? गच्छतु। गच्छति पठति वदति लिखति हसति पिबति पृच्छति भवति प्रसन्नः भवति प्रसन्नः भवतु। दुःखितः दुःखितः भवति दुःखितः न भवतु न भवतु दुःखितः न भवतु। स्पष्टम्? एतेषां क्रियापदानां प्रयोगस्य। अस्तु, एकमेकं वयं वाक्यं वदामः। बालकः अहं पाठं पठामि, बालकः पाठं पठतु। अहं लेखं लिखामि, बालकः लेखं लिखतु।
अहम गीतं गायामि बालकः गीतं गायतु। अहम नाम वदामि, अन्ये सर्वे म्यूट कुर्वन्तु। हा, अस्तु। एकमेकं वाक्यं वयं वदामः। निर्मला महोदय, वाक्यं वदति वा? आम् आचार्य। हा, एकं वाक्यं। बालकः लिखति, बालकः लिखतु। सुन्दरं। संजय महोदय। अध्यापकः पाठयति, छात्रः पठतु। सुन्दरं, बहु उत्तमं। भास्कर महोदय, प्रयत्नं करोति? आम्। कृपया। मंजुला महोदय, तावत्पर्यन्तं वदतु। जी आचार्य। अहं व्यञ्जनं पाचयामि, भवान् खादतु। अहं व्यञ्जनं पचामि, भवान् भवान् खादतु। सुन्दरं। हाँ, जागृति महोदय। अहं नृत्यं नृत्यामि, बालिका पश्यतु। अहं नृत्यामि, नृत्यं नृत्यामि इति आवश्यकता नास्ति। अहं नृत्यामि, बालिका पश्यतु। बालिका पश्यतु। समीचीनं। मारिया महोदय, स्वागतम्। आम् आचार्य। अहं पठामि, त्वं पाठयति, भवान् पठतु। त्वं पाठयसि, पाठयसि, भवान् पठतु। सुन्दरं, बहु उत्तमम्। अनघा महोदय। आम् आचार्य। जननी दर्शयति, बालकः पश्यतु। कोकिला महोदय। अहं गृहकार्यं करोति, भवान् गृहकार्यं करोतु। अहं प्रभातम् उत्तिष्ठति, छात्रः प्रभातम् उत्तिष्ठतु। अहम् उत्तिष्ठति, अहम् उत्तिष्ठति, छात्रः प्रभातम् उत्तिष्ठतु। अहम् उत्तिष्ठति, उत्तिष्ठामि, गृहकार्यं करोमि। अहं गृहकार्यं करोमि, अहम् उत्तिष्ठामि। प्रभातं न प्रातः, प्रभातं मास्तु, प्रातः। समीचीनं। चन्द्रिका महोदय। आम् आचार्य। अहं जलं पिबामि, छात्रः जलं पिबतु। सुन्दरं। पूर्वा महोदय। अहं नयति, बालकः क्रीडतु। अहं नयति, नयति, बालकः, सॉरी, अहं नयामि, बालकः क्रीडतु। सुन्दरम्। अहं नयामि, बालकः क्रीडतु। सर्वेषां प्रयत्नः उत्तमः अस्ति। किञ्चित् किञ्चित् अवधानपूर्वकं वदामः। अहं नयामि, बालकः नयति। अहं लिखामि, बालकः लिखति, भवान् लिखति। सुन्दरं। मयूरी महोदय, किं पृच्छति? आचार्य महोदय, इसका एक बार हिंदी का एक सेंटेंस बताइए ना, मुझे वो कौन सा टेंस है वो नहीं समझ रहे हैं। जैसे अगर मैंने बोला कि बालकः पश्यतु, तो मतलब मैं क्या बोल रही हूँ? बालक देख रहा है, देख चुका है, देखेगा कि क्या? टेंस में से नहीं है ये। मैं लिख रहा हूँ, आप लिखिए, लिखो। या तो रिक्वेस्ट है या ऑर्डर। मतलब किसी को बोल रहे हैं कि ये चीज करो करके। हाँ, बिल्कुल। सूचना है, परीक्षा में आपको सूचना मिलेगी तो इसी तरह की मिलेगी। आप ऊपर की सूचनाएं पढ़िए। सूचनां पठतु, उत्तरं लिखतु।
रिक्तस्थानं पूरयतु अथवा रिक्तस्थानं पूरयन्तु। अस्तु। इतोपि क्रियापदानि सन्ति, कुत्र कुत्र कथं भवति पुनः एकवारम् अग्रे वयम् अभ्यासं कुर्मः। अहं पुनः वर्तमानकालं वदामि, भवन्तः आज्ञार्थं वदन्तु। गच्छति, गच्छतु। हाँ, सर्वे माइक म्यूट कुर्वन्तु। अम्बरीश महोदय, भवान् माइक अनम्यूट करोतु। पठति, पठतु। पतति, पततु। क्रीडति, क्रीडतु। वदति, वदतु। पिबति, पिबतु। सुन्दरम्। अनिता शिलाडिया, अनिता महोदय, भवती अनम्यूट करोतु। भवती महोदय अनम्यूट करोतु। अहं वदामि, भवती वदतु। महोदय। पिबति, पिबतु। लिखति, लिखतु। नयति, नयतु। पश्यति, पश्यतु। पृच्छति, पृच्छतु। सुन्दरम्। गीता सोलंकी, गीता महोदय, अग्रे भवती वदतु। अहं वदामि, भवती अनुवदतु। पृच्छति, पृच्छतु। भवती, भवती पृच्छति। भवती पृच्छतु। हाँ, मिलति, मिलतु। त्यजति, त्यजतु। भवती क्रियापदमपि अस्ति, भवति। भवतु। भवतु। हाँ, प्रसन्नः भवति, प्रसन्नः भवतु। भवतु। अहं प्रसन्नः भवामि, भवती दीर्घई, भवती प्रसन्ना भवतु। भवान् प्रसन्नः भवतु। खादति, खादतु। जानाति, जानाति, जानातु। तु। हाँ, ति अस्ति परिवर्तनं तु। जानाति, जानातु। करोति, करोतु। सुन्दरं, बहु उत्तमम्। मयूरी महोदय, भवती वदतु। आचार्य। खादति, खादतु। जानाति, जानातु। करोति, करोतु। शृणोति, शृणोतु। ददाति, ददातु। सुन्दरं, बहु उत्तमम्। मनीषा महोदय, भवती वदतु। प्रेषयति, प्रेषयतु। प्रक्षालयति, प्रक्षालयतु। उत्तिष्ठति, उत्तिष्ठतु। उपविशति, उपविशतु। स्थापयति, स्थापयतु। स्मरति। स्मरतु। हाँ, किमपि क्रियापदं वयं पठामः, सर्वत्र इ उ एवं परिवर्तनं भवति। स्पष्टं? वाक्यद्वारा वयम् अभ्यासं कृतवन्तः। अधुना एकम् एकं वाक्यं स्वेच्छया वयं वदामः। कः वदति वाक्यम्? अहं वदामि। मिता महोदया वदतु। आचार्य। अहं विद्यालयं गच्छामि, छात्रः विद्यालयं गच्छतु। सुन्दरं। नेहा हजारे, नेहा महोदया वदतु। अहं कार्यं करोमि, भवान् करोतु। करोतु, पुनः एकवारम्। अहं कार्यं करोमि, भवान् करोतु। भवान् कार्यं करोतु, सुन्दरं। जागृति महोदय।
अहं प्रातः भ्रमणं करोमि, वीणा भ्रमणं करोतु। सुंदरम, बहु उत्तमं। भास्कर महोदय, वाक्यं वदतु। अहं लिखामि, भवान् पाठयतु। सुंदरम, बहु उत्तमं। वैष्णवी महोदय। आम् आचार्य। अहं प्रश्न पृच्छामि, छात्रा उत्तरं वदतु। छात्रा उत्तरं वदतु। समीचीनं। रक्षन्दा महोदय। अहं विपणिं गच्छामि, बालकः आगच्छतु। सुंदरम। हाँ, अहं अहं वदामि। वदतु। स्वागतम्। अहं खादामि, त्वं खादतु। त्वं न, भवान्, भवती, सः, एषः। भवान् भव खादतु। अहं सुंदर खादामि, भवान् खादतु। सुंदरम। मीना महोदय, मीना रावल। अनम्यूट करोतु, म्यूट अस्ति। सोरी सर। अहं क्रीडामि, भवान् क्रीडतु। सुंदरम। प्रवीणा महोदय, किं पश्यति? वाक्यं वदतु। प्रथमम् अनम्यूट करोतु, अनन्तरं वाक्यं वदतु। आम्, वदतु। म्यूट अभवत्, पुनः। अहं श्लोकं पाठयतु, छात्रं श्लोकं पठतु। अहं श्लोकं पाठयामि, अहं श्लोकं पाठयामि, छात्रः श्लोकं पठतु। सुंदरम, बहु उत्तमम्। हाँ, अस्तु, अग्रे पठामः। बालकः पठतु। एकः बालकः। बालकः पठतु, बालकः पठतु, बालकः पठतु, बालकौ पठताम्। बालकः पठतु, बालकौ पठताम्। छात्रः लिखतु, छात्रः लिखतु, छात्रौ लिखताम्। पुत्रः खादतु, पुत्रः खादतु, पुत्रौ खादताम्। खादताम्। शिक्षकः पाठयतु, शिक्षकः पाठयतु, शिक्षकौ पाठयताम्। पाठयतु द्विवचनं, पाठयताम्। संजय महोदय, भवान् वदतु। अम्बरीश महोदय, भवान् वदतु। भवन्तौ वदताम्, भवन्तौ लिखताम्, भवन्तौ कृपया पठताम्। भवान् पश्यतु, भवन्तौ पश्यताम्। वदन्तु सर्वे एकवारं स्व स्थाने। माइक म्यूट स्थापयन्तु, किन्तु वदन्तु। भवान् पठतु, भवन्तौ पठताम्। भवान् लिखतु, भवन्तौ लिखताम्। भवान् हसतु, भवन्तौ हसताम्। भवान् क्रीडतु, भवन्तौ क्रीडताम्। भवान् उत्तिष्ठतु, भवन्तौ उत्तिष्ठताम्। भवान् प्रेषयतु, भवन्तौ प्रेषयताम्। भवान् उपविशतु, भवन्तौ उपविशताम्। भवान् स्थापयतु,
भवन्तौ स्थापयताम् स्थापयताम्। द्विवचनस्य वाक्यं कः कः वदति? पञ्चवाक्यानि आवश्यकानि। एकम् एकं अहं वाक्यं वदामि। वदन्तु। आं वदतु जागृति महोदय। बालकः पठतु बालकः पठतु बालकौ पाठताम्। शिक्षकः पाठयतु पठताम्। शिक्षकः पाठयतु शिक्षकौ पाठयताम्। भवान् वदतु भवन्तौ वदताम्। नर्तकः नृत्यतु नर्तक्यौ नृत्यताम्। नर्तकौ नृत्यताम्। नर्तक्यौ नृत्यताम्। चित्रकारः पेंटिंग को क्या बोलेंगे सर? चित्रं लिखतु। चित्रकारः चित्रं लिखतु। चित्रकारौ चित्रं लिखताम्। सुन्दरं, बहु उत्तमम्। अन्यः कः प्रयत्नं करोति? अभिनन्दनानि। अहं वदामि। आं वदतु, स्वागतम्। भवान् पठतु भवन्तौ पठताम्। भवान् ददातु भवन्तौ ददताम्। भवान् प्रक्षालयतु भवन्तौ प्रक्षालयताम्। भवान् उपविशतु भवन्तौ उपविशताम्। शिक्षकः पृच्छतु बालकौ पृच्छताम्। समीचीनं, सुन्दरं, बहु उत्तमम्। डॉक्टर अम्बरीश महोदय। छात्रः विद्यालयं गच्छति छात्रो विद्यालयं गच्छताम्। सः पठति तौ पठताम्। सः पठतु लोट् अज्ञातमेव वदतु। सः पठतु एकवचनं। सः पठतु तौ पठताम्। सुन्दरम्, उत्तमः प्रयत्नः, अभिनन्दनम्। एकवचनं द्विवचनं स्पष्टम् अस्ति सर्वेषां? कुत्रापि कष्टं तु नास्ति? अस्तु। बालकः पठतु बालकः पठतु बालकौ पठताम्। बालकः पठतु बालकौ पठताम्। बालकाः पठन्तु बालकाः पठन्तु। भवान् लिखतु भवन्तौ लिखताम्। भवन्तौ लिखताम्। भवन्तः लिखन्तु। पुत्रः खादतु पुत्रौ खादताम्। पुत्राः पुत्राः खादन्तु। पुत्राः खादन्तु। छात्रः पृच्छतु छात्रौ पृच्छताम्। छात्राः पृच्छन्तु। छात्राः पृच्छन्तु। शिक्षकः पाठयतु शिक्षकः पाठयतु। शिक्षकौ पाठयताम्। शिक्षकाः पाठयन्तु। सैनिकः देशं रक्षतु। सैनिकः देशं रक्षतु। सैनिकौ देशं रक्षताम्। सैनिकाः देशं रक्षन्तु। रक्षतु रक्षताम्। रक्षन्तु। पठतु पठताम्। पठन्तु। लिखतु लिखताम्। लिखन्तु। पश्यतु पश्यताम्। पश्यन्तु।
सूचनां ध्यानेन पठन्तु, उत्तराणि लिखन्तु, रिक्तस्थानानि पूरयन्तु, कृपया पुस्तकम् उद्घाटयन्तु, पृष्ठसंख्या 35 पश्यन्तु, पृष्ठसंख्या 50 उद्घाटयन्तु, पृष्ठसंख्या 70 पश्यन्तु। सूचना सूचनार्थं पश्यतु, पश्यतां, पश्यन्तु, वदतु, वदतां, वदन्तु। एकवारं सर्वे अपि वदन्तु। माइक म्यूट अस्ति सर्वेषां, म्यूट भवतु, किन्तु वदन्तु। अहं वर्तमानकालं वदामि, भवन्तः आज्ञार्थं वदन्तु। चलति? हाँ, संजय महोदय भवान् म्यूट करोतु, अन्ये सर्वे म्यूट कुर्वन्तु। संजय महोदयः प्रतिनिधिरूपेण वदति। भवन्तः संजय महोदयेन सह वदन्तु। संजय महोदय अत्र वदतु, भवन्तः संजय महोदयेन सह वदन्तु। माइक अन्येषां म्यूट भवतु। अस्तु। पठति, पठतः, पठन्ति। संजय महोदय। पठतु, पठतां, पठन्ति। पठन्तु। पठन्तु। पठतु, पठतां, पठन्तु। उत्तमः प्रयत्नः। हाँ। लिखति, लिखतः, लिखन्ति। लिखतु, लिखतां, लिखन्तु। वदति, वदतः, वदन्ति। वदतु, वदतां, वदन्तु। पश्यति, पश्यतः, पश्यन्ति। पश्यतु, पश्यतां, पश्यन्तु। पिबति, पिबतः, पिबन्ति। पिबतु, पिबतां, पिबन्तु। सुन्दरं, बहु उत्तमं। हाँ, अनन्या महोदय। आचार्य। पृच्छति, पृच्छतः, पृच्छन्ति। पृच्छतु, पृच्छतां, पृच्छन्तु। पठति, पठतः, पठन्ति। पठतु, पठतां, पठन्तु। हसति, हसतः, हसन्ति। हसतु, हसतां, हसन्तु। उपविशति, उपविशतः, उपविशन्तु। उपविशतु, उपविशतां, उपविशन्तु। सुन्दरम्, उत्तमं। जागृति महोदय। पृच्छति, पृच्छतः, पृच्छन्ति। पृच्छतु, पृच्छतां, पृच्छन्ति। पृच्छन्, पृच्छन्तु। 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 लिखति, लिखतः, लिखन्ति। म्यूट अभवत्। लिखन्तु, लिखन्तां, लिखन्तु। ध्यानपूर्वकं। लिखति, लिखतः, लिखन्ति। ओ लिखतु, लिखतां, लिखन्तु। सुन्दरं। स्मरति, स्मरतः, स्मरन्ति। स्मरतु, स्मरतां, स्मरन्ति। स्मरन्तु, स्मरन्तु। स्मरतु, स्मरतां, स्मरन्तु। आगच्छति, आगच्छतः, आगच्छन्ति। आगच्छतु, आगच्छताम्, आगच्छन्तु। समीचीनं, सुन्दरं, सुन्दरं, बहु उत्तमं। यस्य क्रमाङ्कः एकवारमपि न आगतः अस्ति तादृशः इतोपि हस्तम् उत्तोलयन्तु। हैण्ड् रैस् कर्तुम् आप्शन् अस्ति। जायि पण्डित महोदय। आम्। आं महोदय। पश्यति, पश्यतः, पश्यन्ति। पश्यतु, पश्यतां, पश्यन्तु। रक्षति, रक्षतः, रक्षन्ति। रक्षतु, रक्षतां, रक्षन्तु। गच्छति, गच्छतः, गच्छन्ति। गच्छतु, गच्छतां, गच्छन्तु।
चिन्तयति, चिन्तयतु, चिन्तयति, चिन्तयतः, चिन्तयन्ति। चिन्तयतु चिन्तयतां चिन्तयन्तु। सुंदरम, बहु उत्तमम्, अभिनंदनम्। मारिया महोदय। आम् आचार्य। स्मरति, स्मरतः, स्मरन्ति। स्मरतु स्मरतां स्मरन्तु। नयति, नयतः, नयन्ति। नयतु नयतां नयन्तु। पठति, पठतः, पठन्ति। पठतु पठतां पठन्तु। पचति, पचतः, पचन्ति। पचतु पचतां पचन्तु। सुंदरम, बहु उत्तमम्। हाँ, अन्यः अधुना स्वागतम्। सर्वे अपि वदन्ति, जब मैं एक से पूछता हूँ बाकी सब क्या करते हैं, बोलते हैं ना आप लोग अपने स्थान पे? मैं यहाँ पर एक साथ सबको बोलने का अलाउड नहीं कर सकता, लेकिन आपका समय भी सुरक्षित रहे, आपके समय का उपयोग हो, तो आपको अपने ही स्थान पे बोलना है। यहाँ जो बोल रहे हो आपके ही प्रतिनिधि है, ठीक है? अस्तु, अधुना अहम किमपि न वदामि, स्वेच्छया पंचक्रियापदानि स्वीकृत्य वदतु, वदतां, वदन्तु, पठतु, पठतां, पठन्तु, कानिचित् पंचक्रियापदानि। आम् आचार्य। किञ्चित् अहं नाम, ये हस्तोत्तोलनं कुर्वन्ति तेषां नाम वदामि। प्रथमं नेहा, छाया। आम् आचार्य। क्रमशः अवसरं ददामि सर्वेभ्यः। लिखतु लिखतां लिखन्तु। वदतु वदतां वदन्तु। गच्छतु गच्छतां गच्छन्तु। पश्यतु पश्यतां पश्यन्तु। खादतु खादतां खादन्तु। सुंदरम, बहु उत्तमम्। पूर्वा महोदय। आम् आचार्य। नयतु नयतां नयन्तु। क्रीडतु क्रीडतां क्रीडन्तु। खादतु खादतां खादन्तु। पच्छतु पच्छतां पच्छन्तु। वदतु वदतां वदन्तु। पिबतु पिबतां पिबन्तु। सुंदरम, बहु उत्तमम्। पश्यति, धन्यवाद। पश्यति, पश्यतः, पश्यन्ति। पश्यतु, पश्यतां, पश्यन्तु। पश्य, शय, पश्यतु। उत्तमम्। बीना पटेल। बीना महोदय। आम् आचार्य जी। करोति, करोति त्यजतु। करोति, जानाति, जो विशेष क्रियापद थे उनको थोड़ी देर छोड़ दीजिए। ठीक है। लिखति लिखतः लिखन्ति। लिखतु लिखतां लिखन्तु। वदति वदतः वदन्ति। वदतु वदतां वदन्तु। सुंदरम, बहु उत्तमम्। पुष्प महोदय। खादतु खादतां खादन्तु। रक्षतु रक्षतां रक्षन्तु। लिखतु लिखतां लिखन्तु। आगच्छतु आगच्छतां आगच्छन्तु। सुंदरम, बहु उत्तमम्। हाँ, अधुना वाक्यानि वदामः। बालकः आगच्छतु, बालकौ आगच्छतां, बालकाः आगच्छन्तु। पुत्रः पठतु, पुत्रौ पठतां, पुत्राः पठन्तु। एकं शब्दं स्वीकर्तु, एकवचनं, द्विवचनं, बहुवचनं वाक्यानि। अहं वदामि। पुत्रः खादतु, पुत्रौ खादतां, पुत्राः खादन्तु। सुंदरम, बहु उत्तमम्। सैनिकः रक्षतु, सैनिकौ रक्षतां, सैनिकाः रक्षन्तु। सुंदरम। चंद्रिका महोदय। आम् आचार्य। महिला सीव्यतु, महिले सीव्यतां, महिलाः सीव्यन्तु। सुंदरम। बालकः चिन्तयन्तु, बालकौ चिन्तयतां, बालकाः चिन्तयन्तु। एकवचनं पुनः वदति वा? बालकः चिन्तयतु, बालकौ चिन्तयतां,
बालकाः चिन्तयतु चिन्तयन्तु। चिन्तयन्तु यस् नपुंसकलिंगे वाक्यं संभवति वा? नपुंसकलिंगे वाक्यं संभवति वा? न संभवति। न किमर्थम्? संभवति आचार्य। मित्रं जलम् आनयतु, मित्रे जलम् आनयताम्, मित्राणि जलम् आनयन्तु। सुन्दरम्। इतोपि वाक्यानि सम्भवन्ति वा नपुंसकलिङ्गे? कः वदति? अनन्या महोदया वदति वा नपुंसकलिङ्गे? कलत्रमपि अस्तु। यानं गच्छतु, याने गच्छतां, यानानि गच्छन्तु। संभवति वाक्यं? पत्रं पततु। पत्रं पततु, पत्रं पत्रे पततां, पत्राणि पतन्तु। विमानम् आरोहतु। न, विमानम् अहं, भवान् विमानम् आरोहतु। विमानं गच्छतु, विमाने गच्छतां, विमानानि गच्छन्तु। सुन्दरं, बहु उत्तमं। हाँ, मयूरी गृहं महोदय। तिष्ठतु, गृहं तिष्ठतु शुद्धमस्ति वा महोदय? शक्यते, सम्भवति। मयूरी महोदय। रानी पाठक महोदय। भवान् लिखतु, भवन्तौ लिखतां, भवन्तः लिखन्तु। फलं खादतु, फले खादतां, फलानि खादन्तु। हाँ, फल यदि किसी को खाएगा तो फलम खादतु। भवान फलम खादतु तर्हि न। भवान फलम खादतु, भवन्तौ फले खादतां, भवन्तः फलानि खादन्तु। हाँ, मयूरी महोदय वदतु, उक्तवती आसीत्। रजकः आरोहतु, रजकौ आरोहतां, रजकाः आरोहन्तु। सुन्दरं, बहु उत्तमम्। इतोपि वाक्यद्वयं, 2 वाक्य और। बालकः स्नातु, बालकौ स्नातां, बालकाः स्नानन्तु। स्नान्तु। स्नान्तु, हाँ, स्नान्तु। अध्यापकः स्थापयतु, अध्यापकौ स्थापयताम्, अध्यापकाः स्थापयन्तु। सुन्दरं। भास्कर महोदय, 3 वाक्यानि। सर्वः शृणोतु, सर्वो शृणुतां, सर्वे शृण्वन्तु। सुन्दरम्। इतोपि एकं क्रियापदं। बालकः जानातु, बालको जानीतां, बालकाः जानन्तु। सुन्दरं, बहु उत्तमम्। एकं सामान्य जानाति, शृणोति, करोति, इनको थोड़ी देर साइड में रखते हैं। सामान्यम क्रियापदम पठति, वदति, लिखति। रामः पठतु, रामो पठतां, रामाः पठन्तु। सुन्दरं, बहु उत्तमम्। हाँ, मीना रावल महोदय। आम् आचार्य। शिक्षकः पाठयतु, शिक्षकौ पाठयतां, शिक्षकाः पाठयन्तु। सुन्दरं, बहु उत्तमम्। सैनिकः रक्षतु, सैनिकौ रक्षतां, सैनिकाः रक्षन्तु। महिले पश्यतु, महिले पश्यतां, महिलाः पश्यन्तु। एक वचने महिला पश्यतु। हाँ, नेहा महोदय। गायकः गायतु, गायकौ गायतां, गायकाः गायन्तु। सुन्दरं। सर्वेषां स्पष्टता अस्ति खलु? वाक्यानि वक्तुं शक्नुवन्ति? जननी पचतु, जनन्यौ पचतां, जनन्यः पचन्तु। सुन्दरं, बहु उत्तमं। जननी पचतु, जनन्यौ पचतां, जनन्यः पचन्तु। अन्येषाम् अवसरः न आगत, अनन्तरम् अग्रे ददामि अवसरं। समीचीनम्। अधुना अग्रे चलामः। प्रथमपुरुषः सम्पन्नः। अत्र
प्रायः सर्वे मम अपेक्षया आयुः अधिकम् अस्ति, ज्येष्ठाः, अतः त्वम् इति प्रयोगः न सम्भवति। किन्तु अहं शिक्षकः अस्मि न, मम अधिकारः अस्ति न? अस्तु, तर्हि अधिकारपूर्वकं वदामि। अनन्या महोदया, त्वं पठ, त्वं कृपया पठ। भारती महोदया, त्वं कृपया लिख। चंद्रिका महोदया, त्वं कृपया पृच्छ, त्वं पृच्छ। जाई महोदया, त्वं कृपया गच्छ। अम्बरीश महोदय, त्वं कृपया आगच्छ, त्वं कृपया आगच्छ। कृतिका महोदया, त्वं कृपया पश्य। लता महोदया, त्वं कृपया द्वारम् उद्घाटय, त्वं कृपया द्वारम् उद्घाटय, त्वम् उद्घाटय। भवान् उद्घाटयतु, भवती उद्घाटयतु, त्वम् उद्घाटय। भवान् पठतु, भवती पठतु, त्वं पठ। भवान् लिखति, भवती लिखति, त्वं लिख। भवान् वदति, भवती वदति, त्वं वद। भवान् पृच्छति, भवती पृच्छति, त्वं पृच्छ। स्पष्टम्? त्वं शब्दस्य प्रयोगः प्रायेण वयं ज्येष्ठानां कृते न कुर्मः। आयु में जो हमसे बड़े हैं, सम्मानार्थं भवान् अथवा भवती प्रयोगं कुर्मः। किन्तु निकटता बहु भवति तर्हि त्वम् अपि वदामः। भगवान् अस्ति, भवान् इति न्यूनं वदामः, त्वम् इति वदामः, देवः। एवमेव परिवारे अपि। किन्तु सामाजिक व्यवहार अनुसार वयं भवान् भवती इति प्रयोगम् आदरार्थे कुर्मः। अत्र शिक्षणार्थम् अहं त्वम् इति प्रयोगं करोमि। त्वं पठ, त्वं लिख, त्वं वद। भवन्तः शास्त्रवाक्यानि स्मरन्ति वा? सत्यं वद, धर्मं चर, धर्मं चर, स्वाध्यायं मा परित्यज, स्वाध्यायं मा परित्यज। अतिथि देवो भव, मातृदेवो भव, पितृदेवो भव, अतिथि देवो भव, आचार्य देवो भव। स्मरन्ति खलु? उत्तिष्ठ। स्वाध्याय किम् अस्ति महोदय? स्वाध्यायः अध्ययनं, प्रतिदिन दैनिकम् अध्ययनं स्वाध्यायः। वाक्यं किम् अस्ति? स्वाध्यायान् मा प्रमदः इति शास्त्रवाक्यं, किन्तु सरलभाषायां स्वाध्यायं मा परित्यज। मतलब स्वाध्याय को मत छोड़ो, स्वाध्याय मत छोड़ो, परित्यागं न करोतु। अस्तु, अहं वदामि पठतु। भवन्तः किं वदन्ति? पठ। लिखति, लिख। हाँ, अस्तु। प्रवीणा महोदय, माइक अनम्यूट करोतु, अन्ये सर्वे शृण्वन्तु, वदन्तु। प्रवीणा महोदय अनम्यूट कृत्वा वदतु। पठतु। भवती किं वदति? पठ। हाँ, लिखतु, लिख। वदतु, वद। गच्छतु, गच्छ। आगच्छतु, आगच्छ। उपविशतु, उपविश। अधुना अहं वदामि भवान् उपविशतु, भवती वदतु त्वम् उपविश। त्वं शब्द। भवान् उपविशतु, त्वम् उपविश। भवान् लिखतु, त्वं लिख। भवान् पश्यतु, त्वं पश्य। भवान् पिबतु, त्वं पिब। भवती पश्यतु, त्वं पश्य। पश्य।
भवती पठतु त्वं पठ भवती रक्षतु त्वं रक्ष भवती स्मरतु त्वं स्मर समीचीनम् उत्तमं राणी पाठक राणी महोदय आम् अहं वाक्यानि वदामि भवान् अथवा भवती सः सा तत् एतत् अहं किमपि शब्दं वदामि कमपि शब्दं भवती त्वम् इति परिवर्तनं करोतु करोति आम् सः पठति त्वं पठ सः लिखति त्वं लिख सः वदति त्वं वद सः गच्छति त्वं गच्छ सा उपविशति त्वं उपविश सा पश्यति त्वं पश्य एषा वदति त्वं वद सा हसति त्वं हस भवती गच्छति त्वं गच्छ सः आनयति त्वं आनयत आनयतु आनय आनय ओके अस्तु समीचीनम् अग्रे मिली महोदय एषा वदतु त्वं वद ध्वनिः नास्ति कृपया उच्चैः वद इतोपि उच्चैः वद ध्वनियंत्रं समीपे स्थापय आपका माइक अभी दूर लग रहा है मुझे आवाज बहुत वापस ज्वाइन करूं 1 मिनट हाँ करो तो अस्तु हाँ मंजुला महोदय जी आचार्य बालिका पठति त्वं पठ छात्रा लिखति त्वं लिख पुत्रः क्रीडति त्वं क्रीड शिक्षकः पाठयति त्वं पठ शिक्षकः आह्वयति त्वं आह्वय आह्वय सुंदरम् अनन्या महोदय जननी आगच्छति जननी आगच्छ त्वम् आगच्छ जननी आगच्छति त्वम् आगच्छ त्वम् आगच्छ सुंदरम् सः पश्यति त्वं पश्य त्वं पश्य एषः गायति त्वं गाय गाय ये अंग्रेजी वाला गाय नहीं हिंदी वाला भी गाय नहीं हाँ त्वं गाय त्वं गाय एषः गायति त्वं गाय सः गायति त्वं गाय गाय भवान् गायति त्वं गाय गाय स्पष्टं सर्वेषां हाँ आम् आचार्य अस्तु एकवचनं त्वं गाय त्वं गाय त्वं गाय युवां गायतं त्वं पठ युवां पठतं भवन्तौ पठतां युवां पठतं भवन्तौ लिखतां युवां लिखतं भवन्तौ वदतां युवां वदतं स्पष्टं तां तम् अभ्यासं कुर्मः तां तं पठतां लिखतां भवान् भवन्तौ लिखतां त्वं युवां लिखतम् अस्तु मयूरी महोदया वदतु द्विवचनं वदति वा आम् आचार्य
हाँ अन्य सर्वे म्यूट कुर्वन्तु। मयूरी महोदया वदति भवन्तः तया सह वदन्तु। अहं द्विवचनं प्रथमपुरुषे वदामि, भवती मध्यमपुरुषे वदतु। भवन्तौ वदताम्। युवां वदतम्। वदतम्। भवन्तौ पठताम्। युवां क्या क्रिया था? पठताम्। युवां पठतम्। भवन्तौ स्मरताम्। युवां स्मरतम्। अब भवन्तौ स्थाने अहं स्त्रीलिंगे भवत्यौ वदामि, भवती युवामेव। मध्यम पुरुषे युवां। भवत्यौ गच्छताम्। युवां गच्छतम्। भवत्यौ आगच्छताम्। युवाम् आगच्छतम्। सुंदरम, बहु उत्तम। भवत्यौ लिखताम्। युवां लिखतम्। सुंदरम, बहु उत्तम। हाँ, मिली महोदया। जी आचार्य। हाँ, अधुना सम्यक् अस्ति, स्पष्टम्। अस्तु, अहं वाक्यं वदामि प्रथमपुरुष, भवती मध्यमपुरुषपरिवर्तनं करोतु। अहं सः, सा, तत्, एतत् द्विवचने वदामि। सा, ते, ताः, ते, सः, तौ, ते, तौ। भवती युवां द्वारा वाक्यं वदतु। तौ तौ नयताम्। युवां नयतम्। सुंदरम, बहु उत्तमम्। तौ उपविशताम्। युवां उपविशतम्। हाँ, अन्य सर्वे भी वदन्ति। मिली महोदया के साथ आप सब बोल रहे हैं ना? हाँ, ये सब चीजें अलग अलग है। यदि आप बोलेंगे, अभी जिह्वा पे उच्चारण आएगा तो आप आगे बोल पाएंगे, नहीं तो अभी सब ठीक है और जाते जाते गुरुजी की विद्या गुरुजी को वापस। जैसे यहाँ से लेफ्ट हुए और यहाँ से और राइट में सब। अतः वदन्तु। हाँ, तौ हसताम्। युवां हसतम्। सुंदर। एतौ आगच्छताम्। युवां आगच्छतम्। सः, तौ, ते, तौ पठताम्। युवां पठतम्। युवां पठतम्। सा, ते, ताः, ते लिखताम्। युवां लिखतम्। एषः, एतौ, एते, एतौ आगच्छताम्। युवां आगच्छतम्। एषा, एते, एताः, एते गच्छताम्। युवां गच्छतम्। सुन्दरं, बहु उत्तमम्। भेदः स्पष्टः खलु? त्वं गच्छ, युवां गच्छ तम्। त्वं पठ, युवां पठतम्। त्वं लिख, युवां लिखतम्। त्वं हस, युवां हसतम्। सुन्दरं, बहु उत्तमम्। अभिनन्दनं। त्वं हस। संगीता महोदया त्वं वद। सोनल महोदया त्वं वद। संजय महोदय त्वं वद। त्वं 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 युवां यूयं। त्वं युवां यूयं। यूयं वदत। यूयं वदत। त्वं पृच्छ, यूयं पृच्छत। त्वं पठ, यूयं पठत। त्वं लिख, यूयं लिखत। पश्यन्तु, पठ, पठतं, म दूरे करोतु। पठतं, पठत। पठ, पठतं, पठत। लिख, लिखतं, लिखत। वद, वदतं, वदत। त्वं वद, वदन्तु सर्वे। त्वं वद, युवां वदतं, यूयं वदत। यूयं वदत। त्वं आगच्छ, युवां आगच्छतम्। यूयं आगच्छत। सुन्दरं। त्वं पठ, युवां पठतम्।
यूयं पठत। सुन्दरं। सोनल महोदय भवती वदति वा? सुमति महोदय आचार्य सोनल महोदय वदति। ध्वनिः आगच्छति। आप कहीं बाजार में हैं क्या? हाँ, मैं ट्रेन में हूँ सर। अस्तु अस्तु तर्हि मौनं। सुमति महोदय वदति भवती त्वं पठ युवां पठतं यूयं पठत। श्रीमान शिरीष महोदय भवान् वदति वा? आम्। कृपया। लिखति अहं क्रियापदं वदामि, भवन्तः मध्यम पुरुष आज्ञार्थे। लिखति युवां लिखत। त्वं त्वं युवां यूयम्। एकवचनं द्विवचनं बहुवचनं। त्वं लिखत लिखतां सॉरी फिक्स हो गया। चिंता मास्तु। त्वं लिख त्वं लिखित त्वं लिख। अहं पुनः वाचयामि, एक बार बुलवा देता हूँ मैं आपको। त्वं लिख युवां लिखतं यूयं लिखत। सुंदर। त्वं पठ युवां पठतं यूयं पठत। त्वं वद युवां वदतं यूयं वदत। अतिथिः अस्ति। त्वं आगच्छ युवां आगच्छतं यूयं आगच्छत। त्वं उपविश युवां उपविशतं यूयं उपविशत। सुंदर, बहु उत्तम। संगीता महोदय भवती वदति वा? आम्। त्रीणि क्रियापदानि त्वं युवां यूयम्। आम्। क्रियापदं किं? किमपि स्वेच्छया। पठति, लिखति, वदति, हसति, गच्छति, स्वेच्छया किमपि। त्वम् आगच्छ युवाम् आगच्छं यूयम् आगच्छतु। त्वम् आगच्छ युवाम् आगच्छम् आगच्छतं यूयम् आगच्छत। त्वं लिखत युवां लिखतं यूयं लिखत। एकम् इतोपि। त्वं वद युवां वदतं यूयं वदत। सुन्दरं, बहु उत्तमं। मीता महोदय स्वागतम्। आचार्य। त्वं पठ युवां पठतं यूयं पठत। सुन्दरम्। एकम् इतोपि। त्वं गच्छ युवां गच्छतं यूयं गच्छत। समीचीनं। रश्मि महोदय, रश्मि पटेल महोदय। आम् आचार्य। त्वं वद युवां वदतं यूयं वदत। त्वं पठ युवां पठतं यूयं पठत। सुन्दरं। कोकिला महोदय वदतु। त्वं लिख युवां लिखतं यूयं लिखत। कोकिला महोदय। त्वं पच युवां पचतं यूयं पचत। त्वं रक्ष युवां रक्षतं यूयं रक्षत। अनन्या महोदय पर्याप्तम्। त्वं लिख युवां लिखतं यूयं लिखत। लिखत। त्वं लिखत। थ नीच आचार्य। त लिखत। सुन्दरम्। अनघा महोदय वदतु, पूर्णं करोतु। त्वं पचत युवां पचतं यूयं पचत। सुन्दरं। त्वं पच। समीचीनम्। अनघा महोदय। आचार्य।
त्वं लिख युवां लिखतं यूयं लिखत त्वं हस युवां हसतं यूयं हसत। सुंदर। बीना पटेल, बीना महोदय, आमाचार्य स्वागत। त्वं क्रीड युवां क्रीडतं यूयं क्रीडत। एकम इतोपि। त्वं गच्छ युवां गच्छतं यूयं गच्छत। अस्तु, अहम गच्छामि। समीचीनं। भारती जाधव, भारती महोदय, आम् स्वागत। त्वं हस युवां हसतं यूयं हसत। त्वं नय युवां नयतं यूयं नयत। त्वं जिघ्र युवां जिघ्रतं यूयं जिघ्रत। सुंदर, बहु उत्तम। श्रीमान रमेश महोदय, त्वं युवां यूयम्। त्वम् अर्च युवाम् अर्चतं यूयम् अर्चत। त्वं भ्रम युवां भ्रमतं यूयं भ्रमत। सुंदर, बहु उत्तम। मीना रावल, त्वं स्मर युवां स्मरतं यूयं स्मरत। त्वं आनय युवां आनयतं यूयं आनयत। सुंदर, बहु उत्तम। पुष्प महोदय, त्वं क्रीड युवां क्रीडतं यूयं क्रीडत। त्वं सुंदरम। हस युवां हसतं यूयं हसत। सुंदर। गीता महोदय, आचार्य त्वं यच्छ युवां यच्छतं यूयं यच्छत। त्वं पश्य युवां पश्यतं यूयं पश्यत। सुंदरम, बहु उत्तम। सर्वे बहु उत्तम रूपेण वाक्यानि उक्तवन्तः। अमित महोदय, श्रीमान अमित कुमार महोदय, प्रयत्नं करोति। अस्तु, प्रायः सर्वेषां क्रमांकः आगतः। 2-3 लोग हैं, उनको मैंने जानबूझ के छोड़ा है। एतेषां कृते अग्रे अवसरं ददामि। सबको दूंगा। पाठः बहु दीर्घः भविष्यति, किन्तु सर्वेषाम् अभ्यासः आवश्यकः। अतः प्रायः सर्वेषां परीक्षणम् अहं कृतवान्। प्रथमपुरुषः भवान् पठतु, भवन्तौ पठतां, भवन्तः पठन्तु। मध्यमपुरुषः त्वं पठ युवां पठतं यूयं पठत। समीचीनम्। उत्तमपुरुषः बहु सरलः, बहु सरलः। अहं पठामि, वर्तमान काले। अत्र अहं पठामि, किन्तु उत्तमपुरुषः आज्ञार्थ भवान् करोतु, त्वं भवान् पठतु, त्वं पठ इति आदेशं ददामि। स्वस्य कृते अहं कथम् आदेशं ददामि? अहं मम कृते आदेशं दातुं शक्नोमि वा? भवतः कृते प्रार्थनां कर्तुं शक्नोमि, मम कृते कथं प्रार्थनां करोमि? रिक्वेस्ट। किन्तु वर्गम् अहम् आगच्छामि, अनुमतिं स्वीकर्तुं शक्नोमि न? दूसरों को आदेश दे सकते हैं, स्वयं मांग भी तो सकते हैं आदेश। दूसरों को प्रार्थना कर सकते हैं, अपने लिए भी प्रार्थना दूसरों से कर सकते हैं ना? क्या मैं खाना खा सकता हूँ? क्या मैं वाक्य बोल सकता हूँ? तदा अत्र उत्तम पुरुषस्य प्रयोगः भवति। क्लास में आना है एंट्री के लिए, किम अहम प्रविशामि, किम अहम आगच्छामि, अनुमतिं स्वीकर्तुम् उत्तमपुरुषे अपि प्रयोगः भवति। अहं वदामि, प्रश्नः अनुमति, किम अहं वदामि, किम अहं पाठं पठामि। महोदय, शंका अस्ति, जिज्ञासा अस्ति, किम अहं प्रश्नं पृच्छामि। अहं पृच्छामि
न। अहं पृच्छामि सत्यं। प्रारंभकाले क्रियापदं नास्ति। अहं वदामि, अहं वदामि, अहं वदामि चलति। अधुना अहं वदामि, अहं पृच्छामि। महोदय समयः भवति, अहं गच्छामि। अस्तु, अहं गच्छामि, अहं पठामि, अहं वदामि। मी स्थाने नि परिवर्तन। अहं पृच्छामि, पृच्छामि। एक मिनट रुकिएगा। नीरस्व, नीरस्वः, मीरस्वः, नीरस्वः। अहं वदामि, अहं पृच्छामि, अहं लिखामि। अहं वर्तमानकालं वदामि, भवन्तः आज्ञार्थं कुर्वन्तु। किंतु केवल नी लगाना इतना ही काम नहीं है। नी के साथ में आपको पूछने की टोन बदलनी पड़ेगी। अहम पठामि, मैं पढ़ रहा हूं, आपको सूचना दे रहा हूं। अहम पठामि, मैं अनुमति मांग रहा हूं। एक मिनट, मैं आपका आंसर कर देता हूं अत्र। हाँ, चैट बॉक्स पश्यतु, अहम् उत्तरं प्रेषितवान् अस्मि। एकक्षणं तिष्ठन्तु केवलम्। अहं पठामि, अहं वदामि, अहं लिखामि, अहं गच्छामि, अहं खादामि। अहं वर्तमानकालं वदामि, भवन्तः परिवर्तनं कुर्वन्तु। अहं वदामि, अहं वदामि, अहं वदामि, अहं पठामि, अहं पठामि, अहं लिखामि, अहं लिखामि, अहं हसामि, अहम् आगच्छामि, अहम् उपविशामि, अहं चिन्तयामि। सुंदरं, बहु उत्तमं। पठामि, पठानि, लिखानि, नीरस्व। पठामि अत्रापि मी ह्रस्वः, लिखानि अत्रापि नि ह्रस्वः। अस्तु, अग्रे अस्ति द्विवचनम्। आवां लिखावः, आवां लिखावः, वयं लिखामः। अत्र विसर्गः नास्ति। अहं लिखामि, आवां लिखाव, वयं लिखाम। अहं चिन्तयामि, अहं चिन्तयामि, आवां चिन्तयाव, आवां गच्छाव, आवां हसाव, आवां पृच्छाव, आवां वदाव। अस्तु, अधुना वयं पुस्तकस्य आधारेण पठामः। पुस्तकम् अधुना पठितुं शक्नुमः। वाक्यव्यवहारः पुस्तकम्। द्वितीयः स्तबकः, तृतीयः पाठः। पृष्ठसंख्या 96 अधिकं 100, 196। पश्यन्तु, वयं वर्तमानकालं पठितवन्तः, वयम् आज्ञार्थं पठामः। अत्र क्रियापदस्य प्रकारद्वयम्। अब दो प्रकार हम पढ़ रहे हैं, तो दोनों को याद रखने के लिए कुछ नाम दे सकते हैं क्या? देना चाहिए नाम दोनों को। आम। हाँ, स्मरणं भवतु। एतदर्थं नाम अस्ति, वर्तमानकालस्य नाम अस्ति। अहं चैट बॉक्स मध्ये लिखामि, भवन्तः पश्यन्तु तत्र चैट बॉक्स। वर्तमान कालस्य नाम लिखामि। हाँ, सम्यक् अस्ति। वर्तमान कालस्य नाम अस्ति वदन्ति सर्वे मया सह।
माइक म्यूट कुर्वन्तु भवतां माइक वर्तमानकालस्य नाम अस्ति लट् लकारः। वर्तमानकालस्य किं नाम अस्ति? लट् लकारः। वर्तमानकालस्य किं नाम अस्ति? लट् लकारः। आज्ञार्थः, आज्ञार्थस्य अपि नाम अस्ति लोट्। लोट् लकारः। लोट् लकारः। भवतां मनोरंजनार्थम एतानि नामानि सन्ति। आपको आसानी से हंसते हंसते याद हो जाए, थोड़ा मनोरंजन हो जाए। लट् लकारः, लट् लकारः, लोट् लकारः, लोट् लकारः। लट् लकारः यदि वदामि तस्य अर्थः भवति वर्तमानकालः। लोट् लकारः इति वदामि तस्य अर्थः भवति आज्ञार्थः। रख सकते हैं याद ये दो छोटे से नाम? आचार्य। हाँ, आपकी इच्छा तो अपने लिए और नहीं हो तो मेरे लिए याद रखना। ठीक। हाँ, पुनः पुनः अहम स्मरणं कारयामि, मम दायित्वमस्ति। वर्तमानकालः कः लकारः? लट् लकारः। आज्ञार्थः कः लकारः? लोट् लकारः। हाँ, इसको लकार क्यों बोलते हैं? तो इसकी शुरुआत जो हो रही है, पहला अक्षर वो ल है। इसका शुरुआत का जो पहला, लट का भी पहला अक्षर ल है, लोट का भी पहला अक्षर ल है, इसलिए इसको लकार बोलते हैं। अकार, उकार, मकार। अकार का अर्थ है अ अक्षर, उकार का अक्षर है उ अक्षर, मकार ओम शब्द अस्ति अत्र त्रीणि अक्षराणि सन्ति। अकार, उकार, मकार। अकार इत्युक्ते अ, उकार इत्युक्ते उ, अ और ओम से ओ बनता है, और मकार इत्युक्ते म, ओम। इसलिए उसको अकार, उकार और मकार बोलते हैं। सम्यक्। अधुना अग्रे चलामः, पाठ्यपुस्तकं प्रति गच्छामः। द्वितीयः स्तबकः, तृतीयः पाठः। सर्वे माइक म्यूट कुर्वन्तु, ध्वनिः गच्छति। मम ध्वनिः प्रतिबिम्बः भवति, प्रतिध्वनिः भवति। हाँ, द्वितीयः स्तबकः वाक्यव्यवहारपुस्तकस्य द्वितीयः स्तबकः तृतीयः पाठः। आज्ञा, प्रार्थना आदिषु अर्थेषु। आज्ञा अर्थ, प्रार्थना अर्थ। आज्ञा मतलब त्वम् उत्तिष्ठ, और प्रार्थना था कृपया त्वम् उत्तिष्ठ। वाक्यम एकमेव अस्ति, त्वम् उत्तिष्ठ, त्वम् उत्तिष्ठ, किन्तु वक्तुं वदनस्य उच्चारणस्य भेदः अस्ति। त्वम् उत्तिष्ठ, त्वम् उत्तिष्ठ, त्वं पठ, त्वं पठ। एक मालिक यदि अपने नौकर से बोलता है तो ज्यादातर आज्ञार्थ में होता है। ए कार्यं कुरु, अत्र किं पश्यति, तत्र गच्छ, कार्यं कुरु, लेखं लिख, पाठं पठ, पुस्तकम् आनय। किन्तु माता पुत्रं वदति, शिक्षकः छात्रं वदति, मित्रः मित्रं वदति निवेदनम्, अथवा पुत्रः जनकं वदति, छात्रः शिक्षकं, महोदय त्वं पठ, त्वं लिख, पुत्र त्वम् आगच्छ। अधुना वयम् अत्र पश्यामः। आज्ञा, प्रार्थना आदिषु अर्थेषु लोट, लोट इत्युक्ते लोट लकारः। ये जो अभी हमने अभ्यास किया, पठतु, पठताम, पठन्तु, पठति से पठतु तक आए, तो पठतु, पठताम, पठन्तु ये प्रथम पुरुषः, अनन्तरं पठ, पठतम, पठत मध्यमः पुरुषः, पठानि, पठाव, पठाम ये उत्तम पुरुष। ये 9 शब्दों का एक ड्राफ्ट हमने जो पढ़ा, एक प्रारूप हमने जो पढ़ा, पठताम, लिखताम, वदताम, सब पे अप्लाई होगा। इस जो बॉक्स को या इस ड्राफ्ट को हमने नाम दिया है लोट लकार। कौन से अर्थों में होता है? आज्ञा अर्थेषु, प्रार्थना आदि अर्थेषु। अस्तु, सूचना ध्यानेन पठन्तु। पाठ्यबिन्दुः प्रथमं सर्वप्रथमं सरलता दृष्ट्या अत्र लोट मध्यम पुरुषे प्रयोगाः सन्ति।
मैंने आपको जो अभ्यास करवाया प्रथम पुरुष से उस क्रम से लाया, किंतु अत्र सरलता दृष्टिया आपकी स्मरण शक्ति का आपको याद रहे उसके ध्यान भी रखना है ना हमें। अतः अत्र भिन्नः क्रमः अस्ति। सूचना ध्यानेन पठन्तु। अरे सूचना में भी पठन्तु आ गया, ये कहाँ से आया? किमर्थम? छात्रः ध्यानेन पठन्ति। हाँ, समयः किंचित अधिकः अभवत्, किंतु ये जो मैंने आपको पढ़ाया है वो पुस्तक में आपको दिखा देता हूँ ताकि आप होमवर्क कर सके, इसके लिए मैंने लिया है। जो कुछ आपको पढ़ाया है वही रिपीट होगा यहाँ पुस्तक में, केवल क्रम चेंज होगा। तो एक 10-15 मिनट में मैं इसको समाहार करता हूँ, जितना जल्दी हो उतना। अस्तु, तो पठन्तु। पश्यतु, मार्गे गच्छामः, रेड लाइट, ग्रीन लाइट, येलो लाइट भवति। यदि हरितदीपः अस्ति तस्य अर्थः तात्पर्यमस्ति चल। रक्तदीपः अस्ति तर्हि तिष्ठ। पीतदीपः अस्ति तर्हि चिन्तय, चिन्तनं कुरु, प्रतीक्षां कुरु। जनकः अथवा पितामहः आह्वयति, आगच्छ। जनकः वदति उपविश, त्वम् उपविश। जननी पुत्रं वदति पठ, किं वदति? लिख। भोजन समय किं वदति? खाद। बहु अधिकं वार्तालापं करोति, किं वदति? मा वद। अधिकं मा वद, मौनं तिष्ठ। जलम् अस्ति, पिब। विद्यालयस्य समयः भवति, चल। अर्थः स्पष्टः सर्वेषाम्? आम् महोदय। वर्तमान काले यच्छति, प्रार्थना आदि अर्थे यच्छ मध्यम पुरुषे। किं परिवर्तनमस्ति? सः पठति, ति डिलीट, त्वं पठ। सः लिखति, ति डिलीट, त्वं लिख। त्वं लिख। कर्तुं शक्नुवन्ति न? अधुना अत्र मध्यम पुरुष से प्रारंभ अस्ति। आपको सरलता से धीरे धीरे स्टेप बाय स्टेप चढ़ना है। अभ्यासः 6+100। वर्तमान काले लटि प्रथम पुरुषस्य एकवचनम, प्रथम पुरुष का एकवचनम। लोटि, लोट लकार मध्यम पुरुष एकवचने परिवर्तनम। वर्तमान का प्रथम पुरुष है और मध्यम पुरुष है किसका है? लोट लकार का, आज्ञार्थ का। वर्तमाने खादति, सः खादति, खाद। सः वदति, त्वं वद। सः चलति, त्वं हस, त्वं चल। चलो। सः चिन्तयति, त्वं चिन्तय। ये जहां जहां ती दिख रहा है उसको हटा देना। एक बार म्यूट कुर्वन्तु सर्वे। हाँ, म्यूट कुर्वन्तु सर्वे कृपया। हाँ, त्वं चिन्तय। जितना भी ती दिख रहा है उसको आपको हटाना है, बाकी जैसा है वैसा ही लिखना। ती को छोड़ के पूरा। प्रहरति, प्रहर। चिन्तयति, चिन्तय। प्रेषयति, प्रेषय। किंतु लेखन समय केवलम लिखना है, फॉर्मेलिटी करना ऐसा नहीं। उच्चारणं कृत्वा लिखन्तु। सः प्रेषयति, त्वं प्रेषय। सः प्रविशति, त्वं प्रविश। कर्तुं शक्नुवन्ति? आम् अथवा न? हाँ, एकं विशेषं प्रयोगं दर्शयामि। सः सेवां करोति, त्वं सेवां कुरु। सः करोति, त्वं कुरु। करोति एतस्य परिवर्तनं कुरु। सा सेवां करोति, त्वं सेवां कुरु। सः कार्यं करोति, त्वं कार्यं कुरु। सा अध्ययनं करोति, त्वं अध्ययनं कुरु। सा नृत्यं करोति, त्वं नृत्यं कुरु। अग्रे तस्य एव अनुवर्तनमस्ति, उसी का पुनरावर्तन है। पश्यन्तु, प्रथमं केवलं क्रियापदम् अस्ति, अत्र सर्वनाम शब्दाः अपि सन्ति। सः खादति, बालकः वदति, एषा धावति, भवान् गायति। मध्यम पुरुष आज्ञार्थे परिवर्तनं कर्तुं शक्नुवन्ति?
अस्तु, किन्तु बोल बोल के लिखना है, बिना बोले एक भी वाक्य नहीं लिखना। हाँ, स्मरन्ति? अस्तु, अधुना प्रथमपुरुषे बालकः अस्ति, सः पितामहं वदति, जनकः स्वस्य जनकं वदति, आगच्छतु, उपविशतु, जलम् अस्ति, पिबतु, भोजनं सिद्धम् अस्ति, कृपया खादतु, पुस्तकं ददामि, अहं पुस्तकं ददामि, कृपया गृह्णातु, स्वीकरोतु, मम चित्रम् अस्ति, पश्यतु, भवान् उपविशतु, सः उपविशति, भवान् उपविशतु, सा पठति, सः पठतु, रामः गच्छति, भास्करः गच्छतु, चित्रकारः लिखति, पंचमं वाक्यं, चित्रकारः लिखति, छात्रः लिखतु, सप्तदशं वाक्यं, 17वां वाक्य, सा प्रेषयति, भवती प्रेषयतु, समीचीनं, कर्तुं शक्नुवन्ति? अस्तु, अत्र परिवर्तनं किमस्ति? म्यूट् कुर्वन्तु कृपया। अत्र परिवर्तनं किमस्ति? सः पठति, सः पठतु, एकवचने, तौ पठतः, तः डिलीट, ताम् आगच्छति, तौ पठताम्, ते पठन्ति, पठन्ति, अन्ति डिलीट, अन्तु आगच्छति। अभ्यासः अस्ति कोष्ठके, ऐसा ही पढ़ाया था ना मैंने? प्रथम पुरुष। अधुना मध्यम पुरुषे पश्यन्तु, त्वं पठसि, सि डिलीट, किमपि नास्ति, त्वं पठ, त्वं लिख, त्वं वद, त्वं गच्छ, विशेष क्रियापदानि सन्ति, 8 क्रियापदानि, तानि त्यजन्तु, उनको छोड़ देना, तत्र किंचित भिन्नः नियमः अस्ति, भिन्ना व्यवस्था, पृथक पाठयामि, अलग से पढ़ाऊंगा। अधुना केवलं सरलं सरलं स्वीकुर्मः। युवां पठथः, थः डिलीट, तम् आगच्छति, युवां पठतम्, यूयं पठथ, पठथ, थ डिलीट, त, थ स्थाने त, यूयं पठत, त्वं लिख, युवां लिखतम्, यूयं लिखत। कर्तुं शक्नुवन्ति? कर सकते हैं पूरा? उत्तम पुरुषे पश्यन्तु, अहं पठामि, वर्तमाने, आज्ञादि अर्थेषु अहं पठामि, अहं लिखामि, अहं वदामि, आवां पठावः, विसर्गः अस्ति, वः डिलीट, आवां पठाव, आवां लिखाव, किन्तु प्रश्नशैली, आवां पठाव, आवां लिखाव, आवां गच्छाव। अस्तु, वयं पठामः, वर्तमान काले, अत्र वयं पठामः, वयं चिन्तयामः, वयं हसामः। स्पष्टम? ये सारा का सारा विषय सरल है, किंतु यदि बोल करके लिखेंगे तो ही आपको फायदा होगा। तो लिखते समय बोल करके लिखना नहीं भूलना। अभी आयु जो भी हो हमारी, आपको 3, 4, 5 साल के छोटे बच्चे बनना है, पहली, दूसरी, तीसरी क्लास के 5, 6, 7 साल के, 8 साल के बच्चे बन के लिखना है। आज के लिए आपका चिल्ड्रन डे शुरू। अभ्यासः 8 अधिकं 100। एषः, सः गच्छति, एषः गच्छतु। प्रथम पुरुषस्य प्रयोगः, सीता पठति, लता पठतु, युवकौ हसतः, युवत्यौ हसताम्, युवत्यौ द्विवचनं, हसताम्, एकवचनं, द्विवचनं, बहुवचनं। संगीतज्ञौ गायतः, गायकौ गायताम्, एकवचनं, द्विवचनं, बहुवचनं। ते स्मरन्ति, एते स्मरन्तु। जनाः पश्यन्ति, सज्जनाः पश्यन्तु। ठीक कर सकते हैं ना? हाँ, यहाँ कुछ नए शब्द आएंगे, जैसे मकराः, हरिणाः, कुछ नूतनाः शब्दाः सन्ति, अपरिचिताः शब्दाः सन्ति, तान् रेखांकितान् कुर्वन्तु, उनको अंडरलाइन कीजिए। परिशिष्टं पुस्तके अन्वेषणं कुर्वन्तु।
यदि अर्थः मिलति तर्हि सम्यक। मकराः आपको परिशिष्टम में नहीं मिलेगा, लेकिन मकरः मिलेगा एक वचनम, समझे ना। जनन्यः नहीं मिलेगा, जननी शब्द मिलति। इतना करने के बाद भी जो शब्द नहीं मिला, तान माम पृच्छन्तु अहम वदामि, माम पृच्छन्तु। अस्तु, अग्रे अस्ति नवमः अभ्यासः। 9 अधिकम् 100 मध्यमपुरुषस्य। त्वं सम्पादयसि वर्तमानकालम्, आज्ञार्थे त्वं सम्पादयसि, त्वं त्यजसि त्वं त्यज, त्वं प्रेषयसि त्वं प्रेषय, सरलमस्ति। युवां प्रेषयथः, युवां वारयथः, युवां वादयतम्, युवां वादयतम्, युवां चर्चयथः, चर्चयथ अर्थात चर्चां करोति, चर्चयति चर्चा करना, युवां चर्चयथः, युवां चर्चयतम्। कर्तुं शक्नुवन्ति? बहु अधिकं तु नास्ति गृहकार्यं, भवती तदपि करणीयं थोड़ा सा। अहं गच्छामि, अहं गच्छामि, अहं परिशीलयामि, परिशीलन करना, चेक करना। अहम उत्तरपुस्तिकां परिशीलयामि, अहम परिशीलयामि, मैं चेक करूं क्या। आवाम उपविशावः, आवाम उपविशाव, आवां गायावः, आवां गायाव, वयं गायामः, वयं गायाम। क्रमशः अस्ति प्रथमपुरुषः 10 पर्यन्तं, क्षम्यताम्, एकवचनं 10 पर्यन्तं, द्विवचनं 20 पर्यन्तं, 30 पर्यन्तं बहुवचनं। क्रमशः अभ्यासः अस्ति। जितना आप कर सकते हैं कीजिएगा पूरा, धीरे धीरे। अग्रे एवमेव अभ्यासः अस्ति। अनन्तरं ते छात्रे 12 अधिकं 100, 112वां अभ्यास। ते छात्रे गच्छतु, ते छात्रे गच्छानि, ते छात्रे गच्छताम् अथवा ते छात्रे गच्छाव। किम् उत्तरं सम्यक्? ते छात्रे गच्छताम्। भवती पठ, पठाम, पठतु, पठतम्। भवती। षष्ठम वाक्य, छठा वाक्य छोड़ दीजिएगा, छठा आपको समझ में नहीं आएगा। 5वां 6ठा विशेष क्रियापदम अस्ति, जानाति, शृणोति। पुष्पा महोदय, भवत्याः दूरवाणीतः बहु कोलाहलः अस्ति, व्यवधानम् अस्ति। पृष्ठतः पश्यतु एकवारं, माइक हिल रहा होगा। करोति, शृणोति, जानाति विशेष क्रियापदानां प्रश्नाः सन्ति, तान् त्यजन्तु, उनको छोड़ दीजिएगा। परिशिष्ट में देख के भी नहीं लिखना। जब तक अहम न पाठयामि तावत पर्यंतम न लिखन्तु। वो सारे प्रश्न के लिए नोट कीजिए कौन कौन सा प्रश्न आपने छोड़ा है। तो 5, 6, 7 अत्र विशेष क्रियापदानि सन्ति। अग्रे 15, 14 इस पेज पे बहुत सारे हैं। विशेष क्रियापदानि सर्वाणि त्यजन्तु। अत्र पर्यन्तं गृहकार्यम् अस्ति। 7 अधिकं 200, 207 पेज पर्यन्तम्। अग्रे अभ्यासः अस्ति, केवलम् एकवारं पठितुं शक्नुवन्ति, ये सब समझ में आएगा आपको, किन्तु लेखनं नास्ति। पठितुं शक्नुवन्ति, पठित्वा अवश्यम् आगच्छन्तु। किन्तु लेखनं नास्ति। 213 तक, 13 अधिकं 200 अत्र पर्यन्तम् एकवारं पठन्तु। वर्गं वयम् अत्रैव सम्पन्नं कुर्मः। चन्द्रिका महोदय, माइक डिस्टर्ब अस्ति बहु भवत्याः, अहं म्यूट करोमि। अस्तु, तर्हि वर्गं वयम् अत्रैव सम्पन्नं कुर्मः। एषः आज्ञार्थः अस्ति, लोट् लकारः इति एतस्य नाम। अद्य वयम् एतत् पठितवन्तः। आचार्य, गृह कार्य कितना पेज तक दिया? 7 अधिकं 200, 100, 200 क्षम्यताम्।
214 207 पर्यन्तं लेखनम् अस्ति 208 से 214 पर्यन्तम एक बार हम पठन्तु। समझ में सब आएगा आपको, पर वहां पर जो पढ़ना है वो पढ़ने के बाद हम गृह कार्यं पूर्णं करेंगे। तत्र लोट् लकारस्य अपि प्रयोगः अस्ति, संबोधनस्य अपि प्रयोगः अस्ति। तत् पठित्वा वयं गृह कार्यं लिखामः। अतः अद्य लेखनं मास्तु। अस्तु, एकवारं शान्तिमन्त्रं वदामः। येषां विलम्बः भवति गन्तुं शक्नुवन्ति, अनन्तरं वयं चर्चां कुर्मः परस्परचर्चा। अहं सर्वेषां मैक् म्यूट् करोमि, स्वस्थाने एव भवन्तः वदन्तु। ॐ सर्वे भवन्तु सुखिनः, ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमः। सभी को सादर नमस्ते। पुनर्मिलामः। नमो नमः। धन्यवाद महोदय। नमो नमः आचार्य। नमो नमः आचार्य। नमो नमः। स्वागतं। नमो नमः। नमो नमः। धन्यवाद संध्या। नमो नमः। नमो नमः आचार्य। आचार्य वैसे तो हम नमो नमः आचार्य। ये गन्तुम् इच्छन्ति प्रथमं तेषां कृते अनुमतिः अस्ति, ते गन्तुं शक्नुवन्ति। अनन्तरं वयं चर्चां कुर्मः। किञ्चित् तिष्ठतु। नमो नमः। नमो नमः। अस्तु, पृच्छतु कोकिला महोदय। वैसे तो आचार्य नपुंसकलिंग पत्रम पतत उसको भी आज्ञा नहीं दे सकते, लेकिन आत्मकथा लिखते हैं तभी उसमें उसका उपयोग होगा। ऐसा होता है, फिर कभी कभी आज्ञा नहीं दे सकते हैं। आज्ञा और कुछ व्यवस्था अर्थ में भी प्रयोग होता है, जैसे कि ऐसी व्यवस्था करो कि कोई पत्ता नहीं गिरे, तथा व्यवस्थां करोतु एकम अपि पत्रम न पततु। तो ऐसे अवसरों पर वहां भी इसका प्रयोग होता है, किंतु अधुना प्रारंभिक स्तरे स्मः, अतः बहु व्याख्यानम न आवश्यकम, संक्षेपेण अवगच्छामः। जिसको समझ में आता है वो आत्मकथा के लिए समझे, वैसे ही समझे, और नहीं है तो केवलम अभ्यासार्थम। अधुना बहु व्याख्यानम न आवश्यकम, अतः केवलम अस्ति वयं शिक्षणं कुर्मः। अनन्तरं कः कुत्र प्रयोगं करोति वयम् अग्रे गत्वा अधिकं कर्तुं शक्नुमः। उत्तमं, सत्यं वदति। धन्यवादः। हाँ, सोनल महोदय हस्तोत्तोलनं करोति। किमपि पृच्छति वा? नास्ति। न आचार्य। अस्तु अस्तु, सम्यक्। अन्यः कस्यापि प्रश्नः अस्ति वा? किमपि प्रष्टुम् इच्छति? वाक्यव्यवहार अभ्यास क्रम 4014 तस्य महिले गायति गायतः गायन्ति इति सम्यक् अस्ति न? स्त्रीलिङ्गे